ननु यथावस्थितव्यवहारानुगुणं ज्ञानं प्रमा इत्युक्तम् एतच्च एवञ्च स्मृतेरपि प्रमावस्थितव्यवहारानुगुणज्ञानत्वेन प्रामाण्यात् स्मृतेरपि प्रमाणत्वेन परिगणनात् च एव प्रमाणानि इति कथं प्रतिपाद्यत इति चेत् उच्यते स्मृतेः प्रमाणत्वेन संस्कारसापेक्षत्वात् तस्याः प्रत्यक्षमूलत्वात् मूलभूते प्रत्यक्षे अंतर्भाव इति न पृथक् प्रमाणत्वकल्पनम् अतः प्रमाणानि त्रीण्येवेति सम्भवति। नैयायिकैः प्रोक्तरीत्या ज्ञानं द्विविधम्, अनुभवः द्विविधः, ज्ञानं स्मृतिः इति। तस्य गुणे अन्तर्भावः। एवं स्मृतिः अपि एकं पृथक् प्रमाणमेव भवितुम् अर्हति खलु इति कश्चन आक्षेपः। यथा ज्ञानं प्रमाणं प्रत्यक्षात्मकम्, अनुमानात्मकम्, उपमित्यात्मकं, शब्दात्मकं प्रमाणं, तथा स्मृत्यात्मकमपि एकं पृथक् प्रमाणं किमर्थं नाङ्गीकर्तुं शक्यते इति आक्षेपः। यथावस्थितव्यवहारानुगुणज्ञानत्वं खलु लक्षणं प्रमाणस्य प्रमायाः। तादृशप्रमायाः यत् करणं तत् प्रमाणं। यथावस्थितव्यवहारानुगुणत्वं प्रत्यक्षात्मके ज्ञाने यथा वर्तते तथा स्मृत्यात्मके ज्ञाने अपि अस्ति। दृष्टम् अनुभूतमेव अहं स्मरामि, स्मृते च विषये, स्मृते च स्मृत्यात्मके अस्मिन् ज्ञाने ज्ञानत्वमस्ति, यथावस्थितत्वं वर्तते, व्यवहारानुगुणत्वं च अस्ति। एवं यथावस्थितव्यवहारानुगुणत्वस्य तत्र स्मृतावपि विद्यमानत्वात् स्मृतेः अपि प्रमात्वेन रूपेण प्रामाण्यात् स्मृतेरपि यथावस्थितव्यवहारानुगुणज्ञानत्वेन प्रामाण्यात् स्मृतिरपि एकं पृथक् प्रमाणं ज्ञानवत्, प्रत्यक्षात्मकज्ञानवत् किमर्थं न स्यात् इत्येवं रूपेण जिज्ञासायां सत्यां प्रमाणानि त्रीण्येव इत्याकारिका प्रतिज्ञापि भग्ना भवति। चत्वारि प्रमाणानि इति वक्तव्यमापद्यते। अतः स्मृतेः प्रामाण्यात् त्रीण्येवेति कथम् इत्येवं रूपेण आक्षेपे सति उच्यते इति चेत् उच्यते स्मृतिः प्रमाणं, तत्र तु सन्देहो नास्ति। यथा प्रत्यक्षात्मकं ज्ञानं प्रमाणं तथा स्मृत्यात्मकमपि ज्ञानं प्रमाणं। स्मृतिः प्रत्यक्षमूला, दृष्टमेव खलु स्मरामि, ज्ञातमेव खलु स्मरामि। अनुमित्या अवगतस्य विषयस्य स्मरणे, अनुमित्या अवगतस्यैव विषयस्य स्मरणं भवितुमर्हति, दृष्टस्यैव विषयस्य स्मरणं भवितुमर्हति, अथवा श्रुतस्यैव अर्थस्य यथार्थस्य स्मरणं भवितुमर्हति। अतः तस्य मूलं प्रत्यक्षमेव, अनुमितिरेव, शब्द एव। अतः तन्मूले शब्दस्यापि मूलं प्रत्यक्षम्, अनुमितेरपि मूलं प्रत्यक्षम्। अतः अन्ततो गत्वा प्रत्यक्षमूलत्वात् स्मृतेः प्रत्यक्षे एव अन्तर्भावः। यदि अनुमित्या अवगतस्य विषयस्य स्मरणं तदानीम् अनुमाने अन्तर्भावः,
शाब्दबोधेन अवगतस्य विषयस्य स्मरणं तदानीं शाब्दबोधे शब्दे अन्तर्भावः इत्येवं रूपेण स्मृतेरपि प्रत्यक्षे एव आहोस्मिति अनुमाने उपमाने वा शब्दे वा अन्तर्भावात् अनुमाने उपमाने अनुमाने शब्दे इत्यपि वक्तव्यस्य आवश्यकता नास्ति। अनुमानशब्दयोरपि मूलं प्रत्यक्षमिति कृत्वा प्रत्यक्षे एव अन्तर्भावात् पृथक् प्रमाणकल्पनायाः आवश्यकता नास्ति। स्मृतिरप्रमाणमिति न वदामः, स्मृतिः प्रमाणमेव। प्रमाणभूतेन अवगतायाः तस्याः स्मृतेः प्रत्यक्षे अन्तर्भावः, अतः पृथक् प्रमाणत्वव्यवस्थायाः आवश्यकता नास्ति। अतः वदति स्मृतेः प्रामाण्य अङ्गीकारेऽपि सा स्मृतिः कथं भवति? संस्कारजन्या स्मृतिः। संस्कार अपेक्षत्वात् तस्याः स्मृतेः संस्कार अपेक्षायाः अवश्य अङ्गीकारात् विद्यमानत्वात् प्रत्यक्षमूलत्वात् मूलभूते कारणभूते निदानभूते प्रत्यक्षे एव अन्तर्भावः इति पृथक् प्रमाणत्वकल्पनं न पृथक् प्रमाणत्वकल्पनं। स्मृतेः पृथक् प्रमाणत्वेन रूपेण स्वीकारस्य आवश्यकता नास्ति। अतः या प्रतिज्ञापूर्वं विहिता प्रमाणानि त्रीण्येव इति सा युक्ता एव। अतः प्रमाणानि त्रीण्येव इति सम्भवति इति प्रमाणसङ्ख्याविषये पुनः अपि अत्र विप्रतिपत्तेः अन्यथा प्रतिपत्तेर्वा अवकाशः नास्त्येव। ननु यथावस्थितव्यवहारानुगुणज्ञानं प्रमेत्युक्तम् एवञ्च स्मृतेरपि यथावस्थितव्यवहारानुगुणज्ञानत्वेन प्रामाण्यात् स्मृतेरपि प्रमाणत्वेन परिगणनाच्च त्रीण्येव प्रमाणानीति कथं प्रतिपाद्यत इति चेत् उच्यते स्मृतेः प्रामाण्याङ्गीकारेऽपि संस्कारसापेक्षत्वात् तस्याः प्रत्यक्षमूलकत्वात् मूलभूते प्रमाणप्रत्यक्षेऽन्तर्भाव इति न पृथक् प्रमाणत्वकल्पनम्। अतः प्रमाणानि त्रीण्येवेति सम्भवति। स्मृतिर्नाम मात्रजन्यं ज्ञानं तत्र च उद्बुद्धसंस्कारो हेतुः संस्कारोद्बोधश्च सदृशा दृष्टचिन्ताद्या स्मृतिबीजस्य चिन्बोधकाः इत्युक्तं प्रकारेण क्वचित् सदृशदर्शनात् भवति, क्वचित् दृष्टात्, क्वचित् चिन्तया आदिशब्देन साहचर्यस्यापि ग्रहणात् तेनापि भवति। यथा देवदत्तयज्ञदत्तयोः सदृशयोर्दर्शनेन यज्ञदत्तस्मृतिः द्वितीया यथा यादृच्छिककालान्तरदेशान्तरानुभूत श्रीरङ्गादिदिव्यदेशस्मृतिः तृतीया यथा चिन्त्यमाने सति श्रीवेङ्कटेशस्य कमनीयदिव्यमङ्गलविग्रहस्मृतिः चतुर्थी यथा सहचरितयोर्देवदत्तयज्ञदत्तयोर्मध्ये अन्यतरदर्शनेन तदन्यतरस्मृतिः सम्यगनुभूतस्य सर्वस्य स्मृतिविषयत्वनियमः क्वचित् कालदैर्घ्यात् याध्यादिना वा संस्कारस्य प्रमोषात् स्मृत्यभावः। स्मृतेः मूलभूते प्रत्यक्षे अन्तर्भावः अस्मत्सिद्धान्तानुगुणः उपदर्शितः। तर्हि
सा स्मृतिः का किमर्थं तस्याः प्रत्यक्षे अन्तर्भावः युक्तः इत्येतदुपपादनीयं खलु। अतः वक्ति संस्कारेण उपजायमाना एषा स्मृतिः, तदपि पूर्वं प्रोक्तम्, उक्तं खलु संस्कारसापेक्षत्वात् तस्याः इति। स्मृतेः संस्कारसापेक्षत्वं वर्तते। संस्कारः कथं जायते? समुत्पन्नेन संस्कारेण सा स्मृतिः अपि भवति। तादृशसंस्कारस्य उत्पत्तावपि विभिन्नकारणादिकं वर्तते। उत्पन्नः संस्कारः यावथा दृढः तावथा स्मरणम् आनयति। कदाचित् तादृशसंस्कारः प्रमुषितः अपि भवति। संस्कारः प्रमुषितः यथा न भवेत् तथा संरक्षणीयः उपासकेन। संस्कारप्रमोषस्य कृते अवकाश एव न देयः। सोऽपि कश्चन संस्कारः उपासकानां कृते शुद्ध्यशुद्धिविषये आचारव्यवहारादिविषये स्नानपूजादिविषये वदन्ति खलु भाषायां हाथ पग धोवानुं, हाथ पग शुद्ध होय तो साधु शुद्ध છે। पदधावनं कदा, हस्तप्रक्षालनं कदा, वस्त्रप्रक्षालनं कदा, वस्त्रप्रक्षालनादिकं कदा कर्तव्यं, कथं कर्तव्यं, शुद्धं स्थानं किम्, अशुद्धं स्थानं किम्, शुद्धस्यापि स्थानस्य पवित्रीकरणं कीदृशम्, एतत् सर्वमपि क्रमशः पूर्वजाः आचार्याः गुरवः संस्कारप्रदातारः उपपादयन्तः दर्शयन्तः अनुष्ठापयन्तः समागच्छन्ति। अनुष्ठापितः उपदर्शितः उपदिष्टः पुनः विस्मृतं न भवेत्, तदर्थं तद् अभ्यासे आनयन्ति। एतादृशः शुद्ध्यशुद्धि आचारादिविषये समागतः अभ्यासः एव उपासनेऽपि भवति। शरीरेन्द्रियादीनां कश्चन संस्कारः, तद्वदेव अन्तरिन्द्रियस्य संस्कारः, तद्वदेव बुद्धेः संस्कारः। बुद्ध्या आत्मनि असकृत् परमपुरुषस्य तस्य दिव्यमङ्गलविग्रहविशिष्टस्य सततम् अनुध्यानं, तदनुध्यानं स्मृतिसन्ततिरूपं, स्मृतिसन्ततिरूपं तदनुध्यानं कदापि प्रमुषितं न भवेत्, तथा अभ्यासः। तदर्थं विविधाः प्रक्रियाः, मन्त्रस्य आलम्बनं, मन्त्रोक्तस्य अर्थस्य आलम्बनं, मन्त्रोक्तस्यापि अर्थस्य अनुसन्धानपुरस्सरम् उक्तानां सर्वेषां कथावार्तादीनां च सततम् अनुध्यानम्। एवं रूपेण परमपुरुषस्य सतत अनुसन्धानस्य कृते कश्चन प्रक्रमविशेषः अस्मत्कृते समुपदिष्टः। अतः एषः सर्वोऽपि अनुसन्धानप्रकारः स्मृत्याधारः। अतः स्मृतिः परिपूर्णरूपेण अस्मत्कृते प्रत्यक्षवत् प्रमाणम्, तदपि प्रत्यक्षमेव एकदृष्ट्या। अतः प्रत्यक्षमूलत्वं स्मृतेः। सा स्मृतिः प्रत्यक्षसदृशमेव अनुसन्धानं सततम् अस्मत्कृते समानयति। अत एव खलु भगवतः सततम् अनुसन्धानं कर्तुम् उद्युक्ताः भवन्ति उपासकाः, उपासनशीलाः।
परमपुरुष अनुसन्धानशीलाः वैष्णव अग्रेसराः। अतः सा स्मृतिः कीदृशी इति चेत् स्मृतेः स्वरूपं वक्ति पूर्व अनुभवजन्यसंस्कारमात्रजन्यं ज्ञानं। पूर्वं कश्चन अनुभवः, अनुभवात् समुत्पन्नः संस्कारः, संस्कारात् मात्रात् संस्कारात् जायते एषा स्मृतिः। संस्कारेण सह प्रत्यक्षाद्यनुभवः अपि अपेक्षितः प्रत्यभिज्ञायाः कृते। अतः प्रत्यभिज्ञातः इमां स्मृतिं पृथक्कृत्य उपपादयितुं संस्कारमात्रजन्यत्वम् अत्र उपपाद्यते। प्रत्यभिज्ञायाम् इन्द्रियस्यापि अपेक्षा वर्तते, अत्र तु तदपि नास्ति। अतः अनुभवात् समुत्पन्नः कश्चन संस्कारः, संस्कारात् मात्रात् जायमाना एषा स्मृतिः। यादृशः संस्कारः तादृशी स्मृतिर्भवति। दृढतरसंस्कारः चेत् दृढतरा अक्षुण्णा स्मृतिः भवति। क्षतिरेव नास्ति, क्षीणता एव नास्ति, तादृशी स्मृतिर्भवति। तादृशी स्मृतिः एव सततस्मृतिः एव परमपुरुषदिव्यमङ्गलविग्रहस्य अपेक्षिता उपासकस्य कृते। अतः एषा स्मृतिः संस्कारमात्रजन्या। तत्र तादृशस्मृतेः उत्पत्तौ संस्कारस्य कश्चन उद्बोधः अपेक्षितः। संस्कारस्तु समुत्पन्नः, समुत्पन्नस्य संस्कारस्य कृते किञ्चिदिव उद्बोधः अपेक्षितः। उद्बोधः भवति चेत् सः संस्कारः एतस्मै अक्षुण्णां स्मृतिं समानयति, उत्तमां स्मृतिं समानयति। संस्कार उद्बोधः कथं भवति? संस्कारस्य जागृतिः। संस्कारः जागृतः चेत् स्मृतिः, अन्यथा नास्ति। इतः 10 वर्षात् प्राक् गोमतीद्वारिकां गत्वा तत्र दिव्यमङ्गल अर्चामूर्तेः दिव्यमङ्गलविग्रहविशिष्टस्य द्वारिकाधीशस्य दर्शनं विहितं। परम् इदानीं सततरूपेण 10 वर्षावधौ तस्य स्मरणं वर्तते वा चेत् कदाचित् मध्ये मध्ये भवति। कदाचित् ओहो